ओम दरिद्रावण्णवकालिषं ज्येष्ठोरस्तस्यवाजिनः सुरभिनवकाकर्त्मणः आयुगं शिदायुधोः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमः बलविकरणाय नमः बलाय नमः बलप्रभदाय नमः सर्वभूतमनाय नमः वामदेवमूर्तये नमः स्थानमध्ये शुद्धोदकस्नानं समर्पयामि शुक्रमसीति आद्यं नहि शुक्रमसे ज्योतिरसे तेजोसे देवावस्त्रिदोत्पन्नचित्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः आज्यस्नानं समर्पयामि वार्षिकदिनाभिक्षिप्तम् आज्यस्नानं समर्पयामि आज्यस्नानं शुद्धोदकस्नानम् आज्यस्नानं समर्पयामि आज्यस्नानन्तरमध्ये शुद्धोदकस्नानं समर्पयामि नमस्ते अस्तु रुद्रभ्य रूपेभ्यो महाशुद्धोदकस्नानं समर्पयामि मदो भातार्ताय ते मदक्षरन्ति सिन्धुः ఒకరెక్కत గుంజాలి ओम मदो भातार्ताय ते मदक्षरन्ति सिन्धुः माद्वेन सन्तोषे मदुनक्तमदोषे मदवत्पार्थिवगुमृतः मदजोरस्तुन पितः मदुमां नवनस्पतिर्मदुमा गुमसूर्यः माद्वेर्गावो भवन्तुनः मधुस्नानं समर्पयामि मधुस्नानान्तरमध्ये शुद्धोदकस्नानं समर्पयामि तत्पुरुषाय ते महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् तत्पुरुषमूर्तये नमः मधुस्नानान्तरमध्ये शुद्धोदकस्नानं समर्पयामि चक्र ओम स्वादभवस्वरिव्याय जन्मने स्वादरुद्राय सोहितो नाम्ने स्वादरुद्राय वरुणाय वायवे बृहस्पतिर्मदमागमदाभ्यः शर्करस्नानं समर्पयामि शर्करस्नानान्तरमध्ये शुद्धोदकस्नानं समर्पयामि शर्करस्नानान्तरमध्ये शुद्धोदकस्नानं समर्पयामि त्रयास्नानः फलोदकप्रियाय महाफलोदकस्नानं పెట్టండి పెడతా పోండి ఉంటాయి మీరు పెడతా పోతుంటే అవి కింద వస్తాయి బాగా చుట్టూ పెట్టండి అట్లా పెట్టండి పెట్టలేండి నేను బోరేసండి చెప్పండి పర్లేదు ఓం యాః ఫలనీత్యా బలావృత్పాయాశ్చ పుష్పిణీః బృహస్పతిర్సూతాతానో మంచన్వగుమ్మసా నారికేళ సముద్భూతా త్రినేత్రంతాయి సంవిత శిఖ్యాదృతా పాప క్రీడాంచ వేలదా సరిపోతుంది సంపత్తు ఇది ద్రాక్ష కూడా ఉంది ఫలస్థానాంతరमध्ये शुद्धोदकस्नानं समर्पयामि द्राक्ष కూడా ఉంది ओषे संवदन्ते सोमे साराज्ञा यस्मै करोति ब्राह्मणस्तु राजन् पारयामसि ओषे स्नानं समर्पयामि मंगलहार మీరు ఎన్ని పెట్టాను ఉంచుకోండి